त्रयोदशं सूत्रम्। पंचांगकं पदमिदं चतुरंगमिव। पंचांगकं इदं पंचांगकं पदं चतुरंगकं कथम् इति यः अस्माभिः विचारितं भाति। यतो हि मन एव शरीराद्याकारेण स्फुरति स्वप्नपदे, विसर्गपदे बिन्दोर्विसर्गेण व्याप्तिप्रतीतेः। अतएव स्वप्नस्य चिदचिद्व्याप्तिदेशे विसर्गमात्ररूपस्य देहस्य कथमात्मस्थानीयस्य वकाररूपे गर्भे सन्निवेशः इति संकेतस्थानतया मिश्राद्वयं वक्ष्यति। पंचांगकम् इति चतुरंगकेण शवर्गेण सह अष्टकोणेन स्थतं समसंख्या सन्निवेशमर्हति। एतत्पदस्य स्वप्नपदस्य पंचांगकं प्रोक्तम्। यारालावाश तदनन्तरं लकारगर्भे गिरिकारः और यकारगर्भे एकारः वकारगर्भे औकारः एवं कृत्वा पंचपदानि भवन्ति। जी। अतएव तस्याशु तस्य अशुद्धतया वक्ष्यते। देहात्मा देह स्वात्मान्तर्गतम् एव अंतःकरणत्रयस्य अंतर्गतत्व अनुमेयं तद्विगत तद्बहिर्विसर्ग तद्बहिर् तत् बहिर्गतस्य तद् बहिर्गतत्वसन्निवेशः तद्व्याप्ति प्रतिपत्त्योपेक्षा उपपद्यत पंचांगकम् इति। वकारस्य बहिरेव लकारसन्निवेशे चतुरंगमेव संसदसाम्प्रदायिकेन वगर्भे लकारगर्भे सन्निवेशरहस्येन पंचांगकम् इति विशेषज्ञैः प्रतिपद्यते इति विज्ञेयः। उक्तमर्यादया विसर्गव्याप्त्यभिमानी पंचांगस्य स्वप्नपदस्य अंगेषु वर्णेषु पशुपदत्वात् इत्यादीनां विक्रमेण सन्निवेशं दर्शयति। पृथ्वी लकार यह देहमयी स्वधामा। पृथ्वी लकार देहमयी स्वधामा। स्वधामा खधामा कर्तृज्ञतेस्य मरुदग्निमयौ यरेफौ। कर्तृज्ञतेस्य मरुदग्निमयौ अरेफौ। व्याप्यैतयोः क्षितिजलौ विकृते लवौ च। व्याप्यैतयोः क्षितिजले विकृते लवौ च। स्वात्मा स्थितस्य वपुषः करणानि गर्भे। स्वात्मस्थितस्य वपुषः करणानि गर्भे। उक्तमर्यादया विसर्गव्याप्य विधाने अचयितावता खधाम्ना आकाशमयी पृथ्वी लकार एव देहमयी
कर्तृज्ञ पुरा यत् प्रोक्तं मन मन एव शरीराद्याकारेण मन एव देहाद्याकारं बिभ्रति तन्मनः पृथ्वी लकार ये देहमयी स्वदखाधाम कर्तृज्ञता यस्य मरुदग्निमयो यरेहो कर्तृत्वं ज्ञातृत्वम् अस्य मरुत् वायुः अग्निमयः जरिफो यकारः रकारः इदानीं युद्धक्रमेण एतावता यरलव इति क्रमेण अस्य त्रिधात्मकत्वं प्रोक्तं तदनन्तरं यरलव इत्यनेन मनसः एव सर्वं स्फुरणं भवति स्वप्नदशायाम् इत्यस्य मीमांसा जाता पश्चात् यकार लकारेर्गर्भे अन्य वर्णानां कल्पनया पंचात्मकत्वम् एवं मोहितं तदनन्तरं लकार देहमयी इदानीं युद्धक्रमेण यरलव इदानीं यरवल इदानीं ल व र य इति युद्धक्रमेण पंच एतेषां पृथ्वी इत्यादीनां अत्र योजना भवति स्वप्नावस्थायां पृथ्वी लकार्य देहमयी खधाम्ना कर्तृज्ञता अस्य कर्तृत्वं ज्ञातृत्वं मरुदग्निमयौ जरिफो वायुमयः यकारः अग्निमयः रकारः व्याप्येतयौ क्षितिजलौ विकृते लवौ च व्याप्ये तयो चितजलौ विकृते लवौ च तेषु व्याप्ये एतयोः अग्नि वायु इत्येषां व्यापनेन व्याप्त्या व्याप्य एतान् व्याप्य यत् परितिष्ठति तत् क्षितिः और जलम ये लकार वकार स्वात्मस्थितस्य वपुषः कर्णानि गर्भे आत्मस्थितस्य वपुषः गर्भे कर्णानि अर्थात् एते तत्सम्बन्धी श्रोत्रतत्व इत्यादि कर्णानि उक्तमर्यादया विसर्गव्याप्य विधाने पंचांगस्य स्वप्नपदस्य अंगेषु वर्णेषु पशुपदत्वाद् पृथिव्यादीनां विक्रमेण सन्निवेशं दर्शयति। पृथिव्यादि यह स्वप्ने लकारः वकारान्तरवर्ती लकारः स्वधाम अगे पठ्यतां सतीशा जी। अन्यस्मिन् पदम् आकाशस्थानं प्राप्ता देहरूपिणी पृथ्वी अस्य पृथ्वीरूपस्य देहस्य विसर्ग प्रमातुः मरुदग्निमयौ वायुवग्निरूपौ यरेफौ कर्तृस्थिते कर्तृज्ञता क्रिया ज्ञानकरणे विद्याप्तिपदे सलिल जडाग्निरूपे यत् तत्त्वद्वयं तदिदानीं विक्रमपदे वायु अग्नि जडाग्निस्थानं यकार रेफरूपेण उपलक्षितम्। पृथिव्यात्मनः देहप्रमातुः चिद्व्याप्तौ साधनभूतं क्रियाज्ञानकरणद्वयं भवति इति भावः। क्रियात्मनः देहस्य प्रमातृत्वात् तत्साधनमपि क्रियाप्रधानं भवति इति विज्ञेयम्। वकारात् पूर्वो लकारः वकारश्च लकारः तयोः यकार रेफरूप वायुवग्न्योः व्याप्ये विकृते विकृतिमापन्ने प्रकृत्या वायुवाकाशरूपयोः तत्वयोः क्षितिजलभागौ वकार क्षितिजलौ एवं स्वात्मस्थितस्य वपुषः आत्मस्थानीय वकारगर्भे स्थितस्य देहस्य विसर्गप्रमातुः गर्भे करणानि भवन्ति इति शेषः। विसर्गस्य स्वव्याप्तिपदे चित्पदावच्छेदनियमात् आकाशादिरूपस्य विसर्गपदस्य संस्थानविशेषेणैव चेदनवच्छेदो गम्यते। विसर्गप्रमातृसाधनाभ्यां वायुवग्निभ्यां पृथ्वीजलयोरुच्छेदो न सिद्ध्यति। वायुना जलस्य उच्छेदः अग्निना पृथिव्या उच्छेदः सम्भवति।
वायुना पृथिवीच्छेदः अग्निना जलस्यच्छेदः न संभाव्यते मग्नः पुमान् वपुषि चित्तमहं क्रियायाम् मध्यः मग्नः पुमान् वपुषि चित्तमहं क्रियायाम् उद्भौ जडांश जठरेऽप्यजडस्तदंशः बुद्धौ जडांश जठरेऽप्यजडस्तदंशः चित्तं प्रमातरिजडांशगता जडांशे इत्थं तं प्रमातरिजडांशगता जडांशे ज्ञानक्रियान्तरवती महानजान्नः ज्ञानक्रियान्तर्भाति महान् जाण्डः पुमान् वपुषि अहंकार क्रियायां बुद्धौ जडांशः जठरे अपि अजडस्तदंशः बुद्धौ चित्तं प्रमादरी जडांशगता अजडांशे ज्ञानक्रियान्तर महानजाण्डः अर्थात ब्रह्मांडः स्वप्नपदे ब्रह्मांड पिंडांड कारणम् अतिलौकिकस्यापि संप्रत्ययः। सुषुप्तिदशा मध्यमा स्थानीयः ब्रह्मांड रूपिणी ब्रह्मांडान्तरवर्ती यथा ब्रह्मांडे संपूर्णं भवति तथैव स्वप्नावस्थायामपि सर्वं घटपटादीनां मग्नः पुमान् वपुषि इदानीं पुमान् आत्मा वपुषि वकार रूपेण चित्त अहंकार बुद्धिः इति अंतःकरण त्रितयानां यरलवेषु जडांश अजडांशः अपि अजडः तदंशः इत्थं जडांशगत अजडांशे ज्ञानक्रियान्तर अवभाति प्रमातरि स्वप्न प्रमातु स्वप्न यथा पिंडांडे स्वप्न प्रमाता स्वप्न प्रमातरि और ब्रह्मांडे हिरण्यगर्भस्य तद्वत् ज्ञान क्रिया अंतः ज्ञान क्रियायोः अंतः अवभाति जडांश गतः अजडांशः ज्ञान क्रियायोरन्तर्वर्ती तया अवभाति। होगा जी मग्न इत्यादि पुमानात्मा वकार रूपः पठ्यताम्। पुमानात्मा वकाररूपः वपुषि लकाररूपे मग्नो भवति इति शेषः। चित्तं वर्तुलकाररूपं पूर्वलकाररूपं मनः अहं क्रियायां यकाररूपे अहंकारे मग्नः इत्यन्वयः। बुद्धौ जडांश जठरे अजडः तदंशः मग्नः इत्यन्वयः। बुद्धेः व्युत्क्रमेण भवति वालाराय इति जी व्युत्क्रमेण अत्र व्यवस्था इदानीं व्युत्क्रमेण भवति इति मनसि स्थापनीयं बुद्धौ स्थापनीयम्। अहं क्रियायां यकाररूपे अहंकारे मग्न इत्यन्वयः। बुद्धौ जडांश जठरे अजडः तदंशः मग्नः इत्यन्वयः। बुद्धेः अग्नित्वं जडाजडरूपत्वं च प्रतिपादितम्। ननु वायुना अहंकारेण पृथ्वीरूपस्य चित्तस्य कबलनम् अग्निरूपया बुद्ध्या जलरूपस्यात्मनः कबलनं पूर्वसूत्रेण उन्मीलितम्। इदानीम् आत्मनः देहेन कबलनं कथम् इति चेत् उच्यते ज्ञानक्रियारूपं करणद्वयं प्रमातुः अङ्गमेव तत्कबलनं फलतः प्रमातृकबलनमेव इति न विरोधः। इत्थम् उक्त निमज्जन प्रक्रियया प्रमातरि वकाररूपे प्रमातरि जडांशगता अजडांशे विसर्ग तदंग निमग्न स्वात्मकी स्वकीयांगे सति ज्ञानक्रियान्तः मनोबुद्धिकरणः।
मनोबुद्धिरूप विमर्शगर्भात् इत्यर्थः। महान् अतिविततः अजाण्डः ब्रह्माण्डः अवभाति निर्गच्छति विमर्शस्वगर्भादन्तः प्रपञ्चोन्मीलनानन्तरं बाह्यप्रपञ्चम् उद्वमति इति भावः। स्वप्नपदे ब्रह्माण्डस्य पिण्डाण्ड कारणम् अलौकिकस्यापि सम्प्रत्ययः। जागृति तु ब्रह्माण्डः पिण्डाण्डस्य कारणम् इति दक्षिणमार्गलौकिकप्रतीतिः। वाममार्गस्य योगिनस्तु तु तत्र पिण्डाण्डेव ब्रह्माण्डकारणम् इति निश्चयः सिद्धदर्शने। यामले तयोः अन्यकार्यकारणत्वं योगपद्यसिद्धेः इति शक्त्यात्मनोः पिण्डाण्डब्रह्माण्डयोः अविनाभावः इति। स्पष्टं जातं वाममार्गे वामे ब्रह्माण्डः पिण्डाण्डस्य कारणम्, दक्षिणमार्गे ब्रह्माण्डस्य पिण्डाण्डस्य कारणं, वाममार्गे पिण्डाण्ड एव ब्रह्माण्ड कारणम्। जी यतो हि यत्किमपि ब्रह्माण्डे वर्तते तत् पिण्डाण्डे न्यस्यते वाममार्गे सम्यगन्यसनं न्यासः न कुमुदितं बुद्धि इति वामाचारे पिण्डाण्ड एव ब्रह्माण्ड कारणम् इति निश्चयः सिद्धदर्शने। पिण्डेन अंडेन अंडस्य ग्रसनम् इति हठयोगिनः तु न वाममार्गिनः हठयोगिनां मतम्। यामले तु तयोरन्यकारणत्वं यौगपद्यसिद्धेः शक्यात्मनो पिण्डाण्ड ब्रह्माण्डयोर अविनाभावः। विश्वं विराट रूपेण पश्येत भेद निवृत्तये इति भगवान् इति वार्तिककाराः पंजीकरण वार्तिके विश्वं विराट रूपेण पश्येत भेद निवृत्तये अर्थात उभयोः अविनाभावः सव्यापसव्य मार्गे। जी अंतःपदे पिण्डाण्डाङ्गं ब्रह्माण्डम् इति पठ्यताम्। अंतःपदे पिण्डाण्डाङ्गं ब्रह्माण्डम् इति, बहिःपदे ब्रह्माण्डाङ्गं पिण्डाण्डम् इति समविवेकः। इदानीं पशोः स्वरूपभूतात् पिण्डाण्डाद एव उदितस्य ब्रह्माण्डस्य दर्शनेन अयं विपरीतप्रतीतिरूप विमर्शविलासः तं विवृणोति। पिण्डाण्डादेव उदितस्य ब्रह्माण्डस्य अर्थात् अत्र किमपि वामाचार समाश्रयः प्रतीयते। जी पिण्डाण्डमूलमभिमूलमिवास्य भाति पिण्डाण्डमूलमपि मूलमिवास्य भाति ब्रह्माण्डमन्तरमपि बाह्यमिवास्य चित्रम्। ब्रह्माण्डमन्तरमपि बाह्यमिवास्य चित्रम्। मायाविमोहितदृशा तदनुर्निरीक्ष्य मायाविमोहितदृशा तदनुर्निरीक्ष्य स्वाङ्गानि पञ्चकलयत्यणुशक्तिकानि स्वाङ्गानि पञ्चकलयत्यणुशक्तिकानि शक्तिकानि अणोः पशोः शक्यानि पंचधा भवति। पंचधा अस्य शक्तिकानि पंचशक्तयः भवन्ति। पिण्डाण्डमूलमपि मूलमिवास्य भाति। एक मूलमपि मूलमिवास्य भाति। अस्य ब्रह्माण्डस्य मूलं पिण्डाण्डमूलम् इव आभाति। ब्रह्माण्डमन्तरविबाह्यमिवास्य चित्रम्। अत्र वैचित्र्यं किमस्ति? ब्रह्माण्डान्तरवर्ति पिण्डाण्ड इव ब्रह्माण्डमूलम् इत्येव अत्र चित्रम्। अर्थात् अद्भुतं। मायाविमोहितदृशा तदनुनिरीक्ष्य अणुः पशुः वा पशुप्रमाता यद्वा संकुचितप्रमाता
मायया विमोहितः दृश्वानि चक्षुंसि यस्य तेन भ्रान्तः पशुः स्वांगानि पंच कलयत्यं शक्तिकानि। एवं विधः स्वात्मानम् अंगानि वीक्ष्य पंचशक्तिकानि कलयति। पंचभूतात्मक ब्रह्मांडांग दर्शनेन संकुचित भूतात्म स्वरूप पिंडांडानाम् अपकर्ष संकल्पा एव अंतर्वन्तः कलादि षट्कंचुकाः भवन्ति इत्यर्थः। चित्रं माया विमोहितदशा तदनुनिरीक्ष्य स्वांगानि पंच कलयत् अणुशक्तिकानि। अग्रे तानि तानि अंगानि इति अग्रे वक्ष्यते। इदानीं पशोः स्वरूपभूतात् पिण्डाण्डयोः पिण्डाण्डादेवोदितस्य ब्रह्माण्डस्य दर्शने यूयं विपरीतप्रतीतिरूपविमर्शविलासः तं विवृणोति। अस्यापि साधनं भवति। पिण्डाण्डयोः यथा पिण्डाण्डमूलं विमूलविवास्य माया विमोहितदशा तदनु ब्रह्माण्डान्तरमपि बाह्यमिव तस्य विमर्शशक्तेः न मोहस्य विलासः मोहस्य विचित्रं माया विमोहित दृष्ट्या एवं वैचित्र्यं प्रतिभाति। तो अत्र साम्यं भवति। विश्वश्च नरश्चासौ इति वैश्वानरः। जी जी। तत्र विराटे पृथिव्यादि ये तस्य हवाई तस्यात्मनो वैश्वानरस्य मूर्धैव स्पीजा चक्षुर्विश्वरूपः प्राणः पृथग्वत्मात्मा बस्तिर्सन्देहं बहुलं संदेहो बहुलं बस्तिरेव रैः इत्यादि आकारेण। अवयवेषु सामान्यत्वम् एव अत्र हेतुः। जी। बाह्यं चित्रं बाह्यमिव यत् परिचिन्नप्रमातृत्वात् स ब्रह्माण्डान्तर्वर्ती सन् बहिर्भूतं ब्रह्माण्डम् मत्तः उत्पन्नम् इति तस्य एवं प्रत्ययः भवति। तस्य परिचिन्नप्रमाणम् पंचांगम पंचमहाभूतात्मकम् पंच स्वांगानि पंच कलयत् अणुशक्तिभिः सह सतु माया प्रमाता पंचभूतात्मकत्वं पंचपिण्डाण्डस्थानानि देहि स्वांगानि कलयति मनुते। अस्य पठ्यते। भवतां शास्त्रं समीचीनं वर्तते। जी जी स्वामिनः। जी रामसलाही जी पठिष्यति। भवता बहु इदानीं भवता इतः अग्रे भवता पठनीयम्। इदानीं पिण्डाण्डे इति ब्रह्माण्ड मूलमपि तस्मैपि देहाभिमानिपादम्। जी जी। क्या स्वामी जी क्या कह रहे थे? पढ़ने के लिए ये कर रहे हैं। ये पेज नंबर आपका ये है ना 74 में 70 तीसरा पिण्डाण्डेति। हाँ पिण्डाण्डेति ना पिण्डाण्ड मूलमपि स्वप्नेपि देहाभिमानिनः विवादं मनोमूलकत्वात् पिण्डाण्ड मूलमपि अस्य पिण्डाण्डस्य स्वयं मूलमिव भाति।
अस्य पिण्डाण्डस्य अन्तरेऽपि मनोनिष्ठत्वात् अन्तस्थमपि बाह्यमेव भाति। चित्रम् अद्भुतम्। स्वान्तस्थस्य स्वव्यापकत्वेन प्रतीतेः अद्भुतत्वात् अणुः संकुचितः प्रमाता। तत्तदेवं विधं ब्रह्माण्डं माया विमोहित दशा माया चमत्कार परिग्रहेण विमोहितया विकृतिं गतया दिशा दिग्विमर्शेन निरीक्ष्य पंच पिंडांडस्थानानि देहादीनि स्वांगानि अणुशक्तिकानि ब्रह्मांडापेक्षया अत्यल्पसाराणि कलयति मन्ते। इदानीं पशोः पंचमहाभूतात्मक दर्शनेन संकुचितात्मभूतात्मक स्वस्वरूप पिंडानाम् अपकर्ष संकल्पा एव अंतर्बंधाः शाब्दव्यवहारिमाणाः षट्कंचुकाः भवन्ति इत्याह। इदानीं पशोः अणुशक्तिकानि स्वल्पशक्तिकानि अपरप्रमातुः पंचशक्तिवशात् पंच अल्पशक्तिकानि पंच स्वांगानि यत् कलयति तेषां तासां विवरणम् अग्रिमे वर्तते। संक्लिप्तवायुषिखिभूजलखापकर्षः संक्लिप्तवायुषिखिभूजलखापकर्षः बन्धासुरन्तरण अणुकस्य कलाप्यविद्या बन्धः स्युरन्तरणुकस्य कलाप्यविद्या रागश्चकालनियति इति कञ्चुकास्ते रागश्चकालनियतीति कञ्चुकास्ते कञ्चुकता सुषुप्ते मायात्मनः प्रथमकञ्चुकतः सुषुप्तेः। यत् प्रोक्तम् अणुशक्तिकानि तस्य इदानीं सुब्रह्मणं क्रियते। अणुशक्तिकानि अर्थात् सीमितत्वं तस्य शक्तेः मायाप्रमातुः शक्तेः सीमितत्वं किं तस्य परिच्छिन्नत्वं कथं भवति। संक्लिप्त वायुः अग्निः पृथ्वी जलः आकाश अपकर्षा बन्धा एभ्यः अपकर्षः एभ्यः संकुचितत्वम् एव बन्धः स्यु अणुकस्य एतेषां बन्धानां किं विधानानि तदग्रे अविद्या कला अविद्या रागकालनियति इति अग्रे वक्ष्यते। तो अत्र अर्थक्रमः नास्ति, पाठक्रम एव तावत् वर्तते। अर्थक्रमः अत्र टीकातः उवनीयः। कलाप्यविद्या रागक्षकालनियति इति कञ्चुकास्ते। ते पंच शक्तिसंकुच हेतूनि पंचकञ्चुकानि सन्ति, पंचकञ्चुकाः सन्ति। मायात्मनः प्रथमकञ्चुकता सुषुप्तेः। सुषुप्त्यादिवशात् पंचकञ्चुकानामपि स्वप्नावस्था सम्बन्धः अस्य शास्त्रस्य अस्य शास्त्रस्य मध्ये पंचकानामपि स्वप्नावस्था सम्बन्धः स्वप्नावस्थातः स्वप्नावस्थया सम्बन्धः। इदानीं पठ्यताम्। अतः संक्लिप्तेति। अच्छा, इदानीं पशोः पंचमहाभूतात्मक ब्रह्मांडांग दर्शनेन संकुचित भूतात्मकस्य स्वरूप पिंडांडानाम् अपकर्ष संकल्पा एव अंतर्बंधाः कलादि शब्द व्यवह्रियमाणाः षट्कंचुकाः भवन्तीत्याह। संक्लिप्तेति। संक्लिप्त वायुशिख भूजल खापकर्षाः संक्लिप्ताः संकल्पिताः वायुवाद्यपकर्षाः यकार रेफ लकार वकार लकार स्थानक स्थान का वायु स्थानक वायु अग्नि क्षिति
जलाकाश संकोचाः अणुकस्य परिच्छिन्नं प्रमातुः अंतर्बन्धाः स्युः संकल्पानां पशोर अंतर्हृदये अवस्थानात् प्रपंच व्याप्ति लक्षण बंध मूलत्वाच्च अंतर्बंधत्वं सुसंकल्प वशात् बद्ध इति प्रसिद्धेः तेषां संकल्प रूप बंधानां यकार स्थानक वायुवादि क्रमेण सिद्ध संपदाय प्रसिद्ध कलादि षट कंचुक रूपतां क्रमेण अनुदिशति कलेत इत्यादि कलेत इत्यादि यकार स्थान वायु संकोच संकल्पः संकल्पः कलानां कंचुको भवति यकार स्थानक वायु संकोच संकल्पः कलानां कंचुको भवति रेपस्थानिकाग्नि संकोचः संकल्पः अविद्यानां कंचुको भवति लकार स्थानक पृथ्वी संकोचः संकल्पः रागा इति कंचुको भवति वकार स्थानक जल संकोचः संकल्पः कालो नाम कंचुको भवति लकार स्थानक आकाश संकोचः संकल्पो नियतिल नाम कंचुको भवति अपरिच्छिन्न प्रमात्यपदे सर्वकर्तृत्वस्य वायोः पशुपदे संकोचात् कलामात्रकर्तृत्वमिति कला सर्वज्ञत्वस्य अग्नेर् विद्यारूपस्य संकोचात् वैपरीत्ये अविद्यात्वं पूर्णत्व शक्तेः पृथिव्याः संकोचे ममेदम् आस्यमिति ममेदासास्यमिति स्पृहा पर्यायरागोदयात् रागत्वं नित्यत्व शक्तेः सलिलस्य संकोचे अनित्यता कल्पनात् कालत्वं व्यापकत्व शक्तेः आकाशस्य संकोचे अत्रैवाहमिति देश नियमान नियमितत्वमिति कलादीनाम् उत्पत्तिः न तु कंचुकः सरिति प्रसिद्धिस्तत्र माया प्रथमेति श्रूयते तस्याः कथं नात्र विवेकः परिचिन्न प्रमाता एव अतएव अस्य पृथक् गणना न कृता योऽयं पंचक कंचुक रूपात् स्वप्नात् पूर्व भाविनी तत्कारण रूपभृता जलसुषुप्तिः सैव माया भेद संसारस्य मूलरूपत्वात् जी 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 मूलरूपत्वात् तस्याः मायात्मनः सुषुप्तेः प्रथमकंचुकतया क्षकारादि ककारान्तवर्णाः शिवादिक्षित्यन्तर्षट्त्रिंशत् तत्त्वरूपाः इति सांप्रदायिकी प्रसिद्धिः अत्र शिवादिक्षित्यन्त तत्त्वानां यथा तत्र शिवादिक्षित्यन्तानां क्षकारादिककारान्तं व्युत्क्रमेण अत्र संगति तस्मिन् ग्रन्थे व्युत्क्रमेण योजना भवति यथा अस्माभिः ककारादि क्षकारान्तानां शिवादि धरान्तम् इति भावना क्रियते अन्वयः क्रियते तत्र विपरीतेन भवति षकारः शिवः भवति ककारः पृथ्वी भवति
साधारणतया अस्मदादीनां क्रमे ककारः शिवः शक्तिर्वा भवति, षकारः पृथ्वी भवति। जी। ते च वर्णाः दुरूपेण लकारेण सह पंचत्रिंशकेन सकार छकारयोः एकवर्णत्वेन संपदाये संप्रतिपन्नत्वात् तत्त्वस्थितिः तथा स्वरवर्गस्य माया तत्त्वरूपस्य अन्तर्गतः तत्त्ववर्गमूले सन्निवेशे अनेन क्रमेण वर्गः माया संवादनी व्यापक मूलम् स्वप्न सन्निवेशे वर्णेषु षड्त्रिंशत्वानि अभिसंवादिनी स्थितिरभिसंवादिनी सर्वखण्डः खण्डो व्यापकखण्डस्य मूलम्। महोदय आयाति? जी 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 यवर्गरूपभेद स्वप्नजित्वात् च वर्गरूपा भेदस्य भेद स्वप्न विश्रांतिपदत्वात् च उत्पत्त्यपेक्षया ज्ञानस्य प्राधान्यं प्रतीत्यपेक्षया क्रियायाः प्राधान्यम् इति ज्ञानक्रिया संसाररूपयोः स्वप्नजागृतोर्मध्ये सर्वकारणस्य सुहृतेः स्वरवर्गरूपस्य सन्निवेश इति स्वरवर्गे स्वप्नवासनारूप यकारो माया तत्वस्थानमिति विवेकः। जी। स्वरवर्गे वासना रूप यकारः तस्मात् आगता ये मन्ये एकारस्य एव एकारस्य संयोगात् यकारः भवति। त्रयेषु एकारः भवति। एचा यवा यावः इति सूत्रेण अय यकारः एकारस्य यकार आदेशः भवति। स्वरवर्गे वासनारूप यकारो माया तत्वस्थानीयम् इति विवेकः। कर्तृत्वशक्तिरनिलः सकलज्ञताग्निः कर्तृत्वशक्तिरनिलः सकलज्ञताग्निर् भूपूर्णता विलयतां भुवियद्विभुत्वम् पूर्णता विलयतां भुवि यद्विभुत्वम् पञ्चापिषक्तय इमा वितताः स्वरूपम् पञ्चापिषक्तय इमा वितताः स्वरूपम् मोर्भवन्त्यपि अपि च संकुचिताः पशुस्तु शम्भोर्भवन्त्यपि संकुचिताः पशुस्तु। अत्र कर्तृत्वादिशक्तिः वायोः सकलज्ञता अग्नेः सर्वज्ञता अग्नेः पूर्णता अविलयता अम्बोः पृथिवी अम्बोः जलस्य वियत् विभुत्वम् आकाशस्य व्यापकत्वम् एवं पञ्चापि शक्तय इमाः वितताः स्वरूपम्। येषां वितताः यदानीम् इमे व्याप्ताः भवन्ति पञ्चशक्तयः पञ्चभूतानां तत्तु शम्भोः भवन्ति। यदानीं संकुचिताः भवन्ति तदानीं पशोः भवन्ति। पंचभूतानां पञ्चशक्तयः
ये ते पशोः संकुचित इदानीं संकुचिताः भवन्ति तदानीं पशोः शक्तयः, यदानीं वितताः भवन्ति तदानीं शम्भोः शक्तयः भवन्ति। जी स्पष्टं सम्यक् अस्ति। इदानीं यकारादिस्थानानां वायुगादिभूतानां पूर्णापूर्णतया जीवशिवस्वरूपकर्तृत्वादि पञ्चशक्तित्वं व्युत्पादयति। अनिलः शिवस्य सर्वकर्तृत्वशक्तिः, अग्निः सर्वज्ञता शक्तिः, भूः पूर्णता पूर्णता शक्तिः, अम्बो अभिलयता अभिलयता नित्यत्व शक्तिः, वियद आकाश यदा विभुत्वं विभुत्वं व्यापकत्व शक्तिः, व्यापकत्वशक्तिः, इमा पञ्चापि शक्तयः निरताः पूर्णाः शम्भो स्वरूपं भवन्ति। संकुचितास्तु पशो स्वरूपं भवन्ति। सर्वस्याः क्रियायाः स्पन्दरूपत्वात् स्पन्दस्य वायुधर्मत्वात् वायोः कर्तृत्वशक्तिता, ज्ञानस्य भासनरूपत्वात् भासनस्य तेजोधर्मत्वात् वह्नेः ज्ञत्वशक्तिता, सम्पन्नतापर्यायस्य पूर्णत्वस्य सकलभोग्यवस्तुमूलत्वात् सकलभोग्यवस्तूनां पृथ्वीमूलत्वात् पृथिव्याः पूर्णत्वशक्तिता, नित्यत्वस्य आप्यायन अविच्छेदमूलत्वात् आप्यायनस्य जलधर्मत्वात् जलस्य नित्यत्वशक्तित्वं, विभुत्वस्य व्याप्तिमूलत्वात् व्याप्तेः आकाशधर्मत्वात् आकाशस्य विभुत्वशक्तिः इति विवेकः। शिवयोः पञ्चशक्तिमयत्वे सामान्ये भेदकं धर्मम् उत्पादयति। स्यात् पञ्चशक्तिमयता प्रकृतिः शिवस्य, स्यात् पंचशक्तिमयता प्रकृतिः शिवस्य, स्वान्तर्जगत्कलनमप्यतदेहिनस्तु स्वान्तर्जगत्कलनमप्यथ देहिनस्तु, बाह्ये जगत्कलनमेव भवेद् विभेदः, बाह्ये जगत्कलनमेव भवेद् विभेदः, आभ्यन्तरस्थजगतोऽपि विमोहशक्त्या, स्वाभ्यन्तरसजगतोऽपि विमोहशक्त्या, शिवस्य प्रकृतिः पञ्चशक्तिमयता भवति। स्वान्तरजगत्कलनं तस्य शिवस्य स्वाभ्यन्तरे स्वस्मिन् स्वात्मस्वभित्तौ कलयति धरणीं या शिवान्तं जगत्, स्वस्मिन्नेव स्वाभ्यन्तरे जगत् संसारं कलयति जी शिवः। देहिनस्तु बाह्ये जगत्कलनं, देहिनः शिवः पशुः शिवव्यतिरिक्तः संकुचितप्रमाता, बाह्ये जगत्कलनमेव भवेद् विभेदः। पशोः जगत्कलनं बाह्यं भवति, स्वाभ्यन्तरस्थजगतोऽपि विमोहशक्त्या, विमोह नाम शक्तिः मोहवशात् तस्य अभ्यन्तरस्थजगतः अपि, यतो हि जगतः शिवस्यपि अन्तर्भूतं पशोरपि अन्तर्गतं, किन्तु शिवः स्वस्मिन्नेव कलयति और जीवः मोहशक्त्या प्रेरितः स्वस्मात् भिन्नं बहिः संसारं कलयति कल्पयति इति एकैव कल्पयति इति शिवप्रसङ्गे, कलयति इति जीवप्रसङ्गे। शिवोः पञ्चशक्तिमयत्वम्, अच्छा ये तो जातं विमोहशक्तयः विपरीतप्रतीतरूपविमर्शो शक्तयः। क्वासिटीका वर्तते शिवयोः पञ्चशक्तिमयत्वे सामान्ये भेदकं धर्मम् उत्पादयति स्यादिति। शिवस्य पंचशक्तिमयता प्रकृतिः स्वभावः स्यात्। अष्टौ मूर्तयः शिवस्येति प्रसिद्धिः। तत् चन्द्रार्कयोस्तेजसि बह्नौ अन्तर्भावात् यजमानस्य चिदात्मन आकाशे तेजसि शिवान्तर्भावात्
ब्रह्मांड रूपेण परिणताः पंचमहाभूता एव शिवस्य स्वरूपम् आकाश प्रभृतिकाः इत्युपन्नम्। शिवस्य जीवाद् भेदकं धर्ममाह स्वान्तर्जगत्कलनमिति। महाभूतपरिणाम रूपाणां जगतां भूर्भुवादीनां महाभूतेषु पाकस्थानात् तदात्मनः शिवस्य स्वान्तर्जगत्कलनम् एतावती शिवस्य प्रकृतिः। अथ देहिनस्तु अथ पक्षान्तरे पंचभूतात्मकत्वात् पंचशक्तिमयस्यैव सतः स्वाभ्यान्तरस्थ जगतः पिण्डाण्डरूपकस्य जीवस्य पिण्डाण्डादेव ब्रह्माण्डोदयः तत्रैव तस्य संस्थानात् स्वाभ्यान्तरस्थ जगतोऽपि इत्युपन्नम्। विमोह शक्त्या विपरीत प्रतीत स्वरूप विमर्शे शक्त्या बाह्ये व्याप्तिभेदे व्याप्तिपदे यज्जगत्कलनं जगताम् अवस्थान संकल्पः तदेव शिवाद्विशेषः भेदको धर्मः। यदा निजस्वरूपं पिण्डाण्ड ब्रह्माण्डस्य मूलतया ब्रह्माण्डात् अधिकं मन्यते तदा स्वस्वरूपस्यैव ब्रह्माण्डत्वे तदुत्तीर्णत्वे च प्राप्ते सति विश्वमय विश्वोत्तीर्ण स्वभावं शिवत्वमेव शिवस्य प्राप्नोति भावः। और स्पष्टम्। इदानीं स्वप्नस्य मिश्रात्मता प्रतिपादनाय तत्र चिदचिद्व्यापि साङ्कर्यं दर्शयति। अत्र आदौ मिश्रात्वं शुद्धात्वम् अशुद्धात्वं किं भवति इति ऊहनीयम्। शुद्धात्वं भवति पुरुषपर्यन्तम् अशुद्धात्वं भवति। अच्छा। मायातः अशुद्धात्वं भवति, कञ्चुकपञ्चकं भवति, मिश्रात्वं शुद्धविद्यामारभ्य शिवपर्यन्तं भवति शुद्धात्वम्। यदा आत्मतत्त्वं वा आत्मतत्त्वं शोधयामि, विद्यातत्त्वं शोधयामि, शिवतत्त्वं शोधयामि इति आचमनसमये अस्माभिः आत्मतत्त्वम् इति उक्ते सति भवति अशुद्धात्वम्। अच्छा। विद्यातत्त्वम् इति उक्ते सति भवति मिश्रात्वम्। जी। शिवतत्त्वम् इति उक्ते सति शिवात्वं शुद्धात्वम् इति स्मर्तुमर्हति। शुद्ध अशुद्धं मिश्रात्वम्। इदानीं स्वप्नस्य मिश्रात्वता प्रतिपादनाय तत्र चित् व्यापी साङ्कर्यं दर्शयति। स्वप्नावस्थायां चित् अचित् इत्युभयोः साङ्कर्यं दर्शयति। अन्तस्थितस्य मनसो ननिपूर्तियोगः। अन्तस्थितस्य मनसो तत्त्वविनिश्चयाय चैत्यस्य तद्वच्चितेरपि न पूर्तिरतो दशेयम्। तद्वच्चितेरपि न पूर्तिरतो दशेयम्। पक्षद्वये स्फुरदपूर्त्यभिपूर्तियोगः। पक्षद्वये स्फुरद्यपूर्त्यभिपूर्तियोगः। अन्तस्थितस्य मनसो नहि पूर्तियोगः। यदा पूर्तियोगः पूर्णतया तस्य योगः पूर्ति उपपत्तिः अर्थात् पूर्णता तत्र न भवति अन्तस्थितस्य मनसः। चैत्यस्य तत् कविलितत्वविनिश्चयायाः। चैत्येन पूर्तेः कविलितत्वविनिश्चयायाः अन्तस्थितस्य मनसः पूर्तियोगः न भवति। तद्वत् चितेरपि न पूर्तिरतो दशेयम्। चितेरपि चैत्यस्य कवलितत्वदशायामपि पूर्तिः न भवति,
और चितेरपि तत्र पूर्तिः न भवति पक्षद्वये स्फुरदपूर्त्यभिपूर्तियोगाः पक्षद्वयेपि पूर्ति अभिपूर्त्योर्योगः स्फुरति अतएव तत्र मिश्रपदं भवति शुद्धार्थं न भवति। टीका पठ्यते अंतर इत्यादि। जी मनसः अंतस्थितस्य चैत्यस्य देव ब्रह्मांड रूपकस्य वेद्यस्य पूर्तियोगः पूर्तिरुपपत्तिः नहीं उपपत्तिः न भवति नहीं तत्कवलितस्तत् विनिश्चयाः तेन उभयविधेन चैत्येन कवलितत्वं व्याप्तत्वं तत् विनिश्चयः प्रतिपत्तिर्दार्ढ्यम् यस्याः सा तथोक्ता चितेरपि वकारस्थानकस्यात्मनोऽपि तद्वत् न यथा चैत्यस्य तथा इत्यर्थः। पूर्तिः चैत्यस्य चिदन्तर्गतत्वे परमार्थे चिद्व्याप्तिरेवास्तु अन्यथा प्रतिपत्ति दोषेण परमार्थस्य न खलु व्याहतिरिति न संकीर्तनीयम्। निर्विकल्प परमार्थो मूलवस्तु निर्विकल्प वशादेव खलु संसाराध्यवसायः नहि पारमार्थिकः संसारः अतस्तत्प्रतीत रूपो विमर्शभाषिता भावाः अतात्विकेन नापह्वनीयाः तथात्वे सर्वस्यापि संसारस्य पन्नवीयत्व प्रसक्तितलं रहस्योपदेशात् उपदेशान्तराय तथाभिः नहीं पारमार्थिकः संसारः जी ये श्रूयताम् निर्विकल्प परमार्थो मूलवस्तुः जी जी निर्विकल्पः ये अन्यथा प्रतिपत्तिदोषेण परमार्थस्य न खलु व्याहतिः इति नाशङ्कनीयम्। प्रतिपत्तिदोषेण प्रतिपत्तिः प्रमातुः प्रतिपत्तिदोषेण परमार्थस्य न खलु व्याहतिः इति नाशङ्कनीयम्। वस्तुतया यदि प्रतिपत्तिः तस्य प्रतीतौ प्रतीति इत्यादौ कश्चित् व्यवधाने सति परमार्थस्य स्वरूपं न वियति तन्न अत्र अस्मिन् प्रसंगे न आशङ्कनीयं तत् न भवति। यतोहि निर्विकल्प परमार्थो मूलवस्तुः निर्विकल्पः परमार्थः मूलवस्तुः निर्विकल्पवशादेव खलु संसारात् व्यवसायः न हि पारमार्थिकः संसारः। मूलवस्तुस्तु निर्विकल्पः पारमार्थिकः संसारः पारमार्थिकः न भवति। प्रतीतिरूप विमर्शभाषिता भावाः अतात्विकत्वेन अपहनवनीयाः। तत्प्रतीतिरूपः तत् नाम संसार प्रतीतिरूप विमर्शभाषिता भावाः अतात्विकत्वेन नापहनवनीयाः। अस्मत् ये सिद्धान्ते तु अतात्विकत्वेन संसारस्य पारमार्थिकत्वाभावात् ते अपहनवनीयाः भवन्ति किन्तु आगमे न भवन्ति। अपहनवनीयाः नाम निराकरणीयाः पृथक्करणीयाः न भवन्ति। तथापि पारमार्थिकत्वाभावे स्वामिचरणाः पारमार्थिकत्वाभावे अतात्विकत्वमेव भवति खलु। हा अतात्विकत्वे सति अपि तत्प्रतीतिरूप विमर्शभाषिता भावाः अतात्विकत्वेन न अपहनवनीयाः। यतोहि यथात्विकत्वाः अनेनैव हेतुत्वेन अपहनवनीयाः। यदा अत्र वेदान्तेषु अपि मिथ्यात्वनिष्ठैदार्ढ्यमेव तावत् भवति प्रतीतिः न भवति अप्रतीतिः न भवति। तथापि सर्वस्यापि संसारस्य
अपहनवनीयत्व प्रसक्तिरित्यलं रहस्योपदेशः किं भवति यदस्माभिः शिवदृष्ट्याम् अधीतं शिवदृष्ट्यां तत्र तु अतात्विकत्वम् अपारमार्थिकत्वं नोक्तं शिवदृष्टौ, तत्र तु उभयं, तत्र यदापि नु प्रसरः न हि पारमार्थिकः संसारः, संसारः पारमार्थिकः नास्ति। अतस्तत्त्वप्रतीतिरूपः रूपविमर्शभासिता भावः अतात्विकत्वेन अपहनवनीयाः। नहीं, अत्र भेदः इत्युक्तौ संसारप्रतीति रूपविमर्शभासिता भावाः अपहनवनीयाः न भवन्ति। जी अतात्विकाः सन्तः अपि ते भावाः अपहनवनीयाः न भवन्ति। अग्रे वक्ष्यति कथं न भवति इति। तो किम् ख्याति यदिरख्याति ख्यातिरेवावशिष्यते तस्मात् पठितं न वा? जी ख्यातिः यदि न ख्यातिः ख्यातिरेव तथापि सर्वस्यापि संसारस्य अपहनवीयत्वप्रसक्तेः यदि संसारे देशे कश्चित् अपहनवनीयः कश्चित् न अपहनवनीयः इति स्थितिः स्यात् इति दशा वा स्यात्, अथवा सम्पूर्णस्य संसारस्य अपहनवीयत्वप्रसक्तिः स्यात्। अस्य उपब्रह्मणं कथं न क्रियते भवतां मते प्रपञ्चे? अत्र ईशसृष्टौ इति वक्तव्यम्। ईश्वरसृष्टेः अपहनवनीयत्वं स्वीक्रियते न वा? अस्माभिः सिद्धान्ते आगमसिद्धान्ते अपहनवनीयत्वं न भवति। स्वामिपदः निर्विकल्पसादेव खलु संसाराध्यवसायः। संसारस्तु अध्यवसायः सविकल्पे भवति, यत् निर्विकल्पवसादेव निर्विकल्पवसादेव खलु संसाराध्यवसायः नाम परमार्थः। यदि परमार्थदृशा विचारः क्रियते चेत् अच्छा परमार्थदृष्ट्या व्यवहारः न दिखते सौ स्तंभ हो जाता। सतीश जी वो हमको क्या है कि पहले तो दूध के लिए बहुत बहुत धन्यवाद सर। अरे बहुत अच्छा, कैसा लगा आपको? बहुत अच्छा, बहुत बेस्ट सर, बहुत। उसमें आधा पानी मिलाया तब भी उसका स्वाद नहीं गया सर। और मैंने 8-10 दिन के बाद चाय वाय लिया सर, 10 दिन 12 दिन के बाद चाय चले, बहुत अच्छा था, कोई दिक्कत नहीं थी। और सर ऐसा है उसका आप PDF भेज दीजिएगा मुझे सर। अभी भेजता हूँ अभी। अच्छा, स्वामी जी कह रहे हैं जो वहाँ उस दिन जो भी विद्वत गोष्ठी में जिन्होंने भी जो भी कहा है उन सब का वो चाहिए लेख। वो देखो सर, आप बताओ इस समय कैसे दे रहे हैं, आप बताइए ना। वो तो अभी खाली बैठे हैं, लिख के दे सकते हैं सभी। नहीं मैं चलो एक दिन जाता हूँ विद्यापीठ व्यवस्था करता हूँ, तो ठीक है। खाली कोई नहीं है कि मैं इस समय किसी से लेने लायक नहीं है, वो टाइप करा के देना है सर। स्वयं पदागता ये परमार्थ दृष्टिया जी तत्वदृष्ट्या निर्विकल्प एव परमार्थ दशा भवति। निर्विकल्पस्य संसरणं व्यवहार दशा भवति। जी अत्र व्यवहार इति पदेन संसरणम् एव ऊहनीयं, लोकव्यवहारः न। जी निर्विकल्पत्वं यत् उक्तं तत् परमार्थस्य निर्विकल्पत्वम् अपेक्षितम्। जी अच्छा, यत् आत्मे
तत्रापि वेदान्तसिद्धान्तेपि सुषुप्ति अवस्थायां यद्वा जाग्रदवस्थायां या प्रतीतिः भवति तस्याः प्रतीतेः सुषुप्तिदशायाः प्रतीतेश्च कश्चित् भेदः तत्त्वतः नास्ति। और स्वप्ने किञ्चित् कालस्थायित्वात् तत्र अस्माकं प्रसक्तिः न भवति, अतएव तत्र मिथ्यात्व इति निश्चयं भवति। तद्विहाय स्वप्नित्यनयोः एका एव दशा इति प्रोक्तं कस्मिंश्चित् संसारस्य औन्नवेस्ति तत्र ध्वनि नयात् संक्रीडा संपदा किंचित ध्वनि न श्रूयते संपदा अवस्तम्भः जाता। नेट इत्यस्य अवस्तम्भः जाता। तत्र गुरु अन्ध इदानीं श्रूयते? इदानीं श्रूयते। पुनः न श्रूयते। पुनः न श्रूयते। वो पुनः न श्रूयते संपदा। तत्त्वे सति नेटवर्क वहाँ नहीं है। नेटवर्क नहीं है, कट भी गए। हो भी गया सर, पर्याप्त है। अच्छा, आ गए। तत्त्वे सति सविकल्पं व्यवहारः सविकल्पत्वम् आश्रयति। व्यवहारस्य ये श्रूयते? नहीं स्वामी, नहीं संपदा। इदानीं श्रूयते? एकैकशब्दः श्रूयते मध्ये मध्ये। तो इदानीं संसारस्य अतात्विकत्वे अपहनवीयत्वं कथं नास्ति आगमसिद्धान्ते जी इति प्रश्नं यत् आपतितं तत् अग्रिमे अन्तरायः इति आगमसिद्धान्ते अन्तरायाः भवन्ति। तेषां वशात् अतात्विकत्वम्
अन्तरायाः नाम ये केचन ये भवन्ति केवलं निषेधमुखम् एव उपजीव्यमानाः केचन जी अद्वैतिनः वेदान्तिनः बौद्धादयः वा भवन्ति ते अतात्विकत्वे तात्विकत्वे अपि अपहनवीयत्वं स्थापयन्ति। आगमिकसिद्धान्ते अतात्विकत्वे सति अपि इदानीं श्रूयते? जी तत्र संसारो सतीश जी आप लिख दीजिए, नहीं सुनाई पड़ रहा है, लिख दीजिए। प्रदाय विरुद्धम् श्रोतयिष्यामः। जी श्रूयते? न श्रूयते स्वामी, न श्रूयते, कथमपि न श्रूयते, बहु विकलः ध्वनिः आगच्छति। अब तो कुछ बिल्कुल भी आवाज नहीं आ रही। नहीं, नेट नहीं आ रही। नेट नहीं है। नमस्ते।